इंद्रो मखवा ददातु धनानि शक्रो धन्यस्वराधाः गर्भाचीनं कृणुता याचितो मनः शुष्टीनो अस्य हविषो दुषाणः यानिनो जनन्धनानि जहर्थशुरो मननाः इंद्रानुवन्तनस्तानि अनेन हविषा पुनः इंद्र आशाभ्यः सर्वाभ्यो भयङ्करत् जेत शत्रून् वितर्षणिः आकूतीर्त्वा कामायत्वा समृद्धेत्वा पुरोदधे अमृतत्वाय जीवसे आकूतिमस्यावसे काममस्समृद्धि इन्द्रस्य युञ्जते धियः आकूतिं देवी मनसः पुरोदधे यज्ञस्य माता सभवा मे अस्तु यदिच्छामि मनसा सकामः हृदयमेन धृतयेन विष्टं सेदड्डिरड्डीगोरत्येत्यन्यान् चित्रवाजीतनिजो वीडुपाणिः सहस्रपाथा अक्षरसमेति पाषाणान्त्वाशापालेभ्यः चित्रभ्यो अमृतेभ्यः इदं भूतस्याध्यक्षेभ्यः विधेम हविषावजं विश्वा आशा मधुना सगोसृजामि नमेवा आप औषधयो भवन्तु यै यजमानो वृद्धो व्यस्यताम् अग्रभीताः पशवः सन्तु सर्वे अग्निः सोमो वरुणो मित्र इन्द्रः बृहस्पतिः सविता सहस्री पूषानो गोभिरवसा सरस्वती तुष्टारूपाणि सुमनक्तु यज्ञैः तुष्टारूपाणि दधति सरस्वती पूषा भगगो सविता नो ददातु बृहस्पतिर्ददिन्द्रः सहस्रं मित्रो दाता वरुणः सोमो अग्निः आनो भरभगमिन्द्रद्युमन्तम् मिते देष्णस्य धीमहि प्ररेखे पूर्व इव पप्रथे कामो अस्मे तमा प्रणवसुपते वसूनाम् मङ्कामं मन्दयागोभिरश्वैः चन्द्रवताराधसा पप्रथश्च सुवर्यवो मतिभिस्तुभ्यं विप्राः इन्द्रादवः कुशिकासो अक्रन् इन्द्रस्तनुवीर्दानि प्रवोचं यानि चकार प्रथमानि वज्री अहन्न हिमन्वपस्ततर्द प्रवक्षणा अभिनत्पर्वतानाम् अहन्न हिं पर्वतेषु श्रियाणं तष्टास्मि वज्रज्ञस्वर्त्यन्ततक्ष बाष्रा इव धेनवः सिन्दमानाः अन्तः समुद्रमोजगुरापः विषायमाणो वृणीति सोमम् त्रिकदृकेष्वपिबत्सस्य आसायकं मघवा दत्तवज्रम् अहन्नेनं प्रथमजामहीनाम् यदिन्द्राहन् प्रथमजामहीनाम् मान्मायिनाममिनाः प्रोतमादाः आत्सूर्यं धनुयञ्जामुषासम् तादीज्ञा शत्रून्न किला विविक्षे अहन् वृत्रं वृत्प्रतरं यगूसम् इन्द्रवज्रेण महता वधेन स्कन्धागूसीवकुलिशेन विरुग्ना अहिश्रेत उपपृथिव्याम् अयोध्येव दुर्मद आहि दुःख्वे महावीरं तु विबाधमृदीशम् नातारीरस्य स्मृतिं वधानाम् सुगुरुजानास्ति इन्द्रशत्रुः विश्वविहाया अरतिः असुर्दधे हस्ते दक्षिणे तरङ्गिर्निशिष्यथत् शवस्य गानशिष्यथत् विश्वस्मा इति शुध्यसे देवत्रा हव्यमोहिषे विश्वस्मा यत्स्कृते वारं ऋण्वति अग्निर्द्वाराभ्युन्वति उदुज्जिहानो अभिकाममीरयन् प्रपृञ्चन् विश्वाभुवनानि पूर्वथा केतुना शिशुमिद्धो युधिष्ठः कामन्नो अग्ने अभिहृजदिग्धः दुषाणो हव्यममृतेषु दूढ्यः आनो रीं बहुलाङ्गोमतींशं युधे हि यक्षदमृतेषु भूषन् अश्विना यज्ञमागतं दाशुषः पुरुतगूससा पूषा रक्षितु नो हृदिम् इमे यज्ञमश्विना वर्धयन्ता इमो रयीजमानाय धत्तम् इमो पशून् रक्षितां विश्रुतो नः
पूषाणः पातु सदमप्रयुच्छन् प्रते महे सरस्वती सुभगे वाजनीवति सत्यवाचे भरमतिम् इदन्ते हब्दकृतवत् सरस्वती सत्यवाचे परभरेम हवीगूषि मानुते दुरिता सौभगानि हरिः ओम् ஒரு வாக்கியம் இருக்கு. அரண்யவிஷ்டமஸ்ய தாம் நவச்ச. அதுல ஒரு வாக்கியம் குறைஞ்சிருக்கு. இதுல சௌபகான் ஏகஞ்ச. இது 6 பஞ்சாதி 11 வாக்கியம். இன்னும் அந்த வாக்கியம் அந்த அனுவாதத்தை முடிக்கணும். தேபிர்வயகம் சுபகா சஸ்யாமா சொல்லு. तेभिर्भयगो सुभगा सस्याम ஹரிஹி ओम